इदानीं सामान्यतया भगवद्गीतायाः विषये वयं सर्वे जानीमः, तस्मात् गीताविषये बहु वक्तव्यं नास्ति इति चिन्तयामि। गीतायां कति श्लोकाः सन्ति? भगवद्गीतायां कति श्लोकाः सन्ति वक्तुं शक्यते? 700 श्लोकाः सन्ति गीतायां। कति अध्यायाः सन्ति गीतायां? 18 अध्यायाः सन्ति। कस्मिन् ग्रन्थे अस्ति भगवद्गीता? महाभारते। महाभारतस्य एकः भागः अस्ति भगवद्गीता। महाभारते पर्व इति वदति, अध्यायः इति नाम पर्व इति वदति। कस्मिन् पर्वणि अस्ति? भिन्नभिन्नपर्व अस्ति, द्रोणपर्व, भीष्मपर्व, भिन्नभिन्नपर्वाणि सन्ति। कस्मिन् पर्वणि भगवद्गीता अस्ति? भीष्मपर्वणि। उत्तमम्। एतानि सर्वाणि कार्याणि वयं जानीमः। भीष्मपर्वणि भगवद्गीता अस्ति, 18 अध्यायाः सन्ति, 700 श्लोकाः सन्ति। कः कं प्रति वदति? गीता कृष्णः अर्जुनं प्रति वदति। कस्मिन् सन्दर्भे वदति? कुरुक्षेत्र युद्धसमये अर्जुनः किञ्चित् निराशायुक्तः जातः, तस्मात् अर्जुनस्य समीपं कृष्णः वदति, तस्य उपदेशं करोति। सा एव भगवद्गीता अस्ति। पश्यतु, तत्र युद्धसमये एवं पाठयितुं शक्यते वा इति एकः प्रश्नः भवति किल। स्वाभाविकतया जनाः पृच्छन्ति, तत्र युद्धं चलति, युद्धमध्ये कथम् एकः गीतां पाठयति? 700 श्लोकाः, कथं 700 श्लोकान् युद्धसमये पाठयति? पाठनं भिन्नभिन्नरीत्या अस्ति किल। इदानीं वयम् इदानीं गीतां पठामः। कथं? प्रतिश्लोकं पठामः, श्लोकस्य अन्वयः, अर्थः, विवरणं, तस्य व्याख्यानं सर्वं श्रुत्वा एव वयं गीताम् अवगच्छामः। किन्तु केचन जनाः केवलं पश्यति चेत् पर्याप्तं, ते अवगच्छन्ति किल। इदानीं बहुविध उपायाः सन्ति सन्देशं दातुं, केवलं सम्भाषणम् एव न। एकवारं पश्यति चेत् बहूनि कार्याणि अवगच्छति किल। एकदर्शनेन बहूनि कार्याणि वयम् अहम् इच्छामि, अहं न इच्छामि, भवान् गच्छतु, भवान् आगच्छतु, किमपि वयं केवलम् एकदर्शनेन कर्तुं शक्नुमः। गीतामपि भगवान् कथम् अर्जुनाय दत्तवान् इत्युक्ते, भगवान् तस्य अन्तरङ्गतः अर्जुनस्य अन्तरङ्गं प्रति सः दत्तवान्। केवलं मुखतः कर्णं प्रति दत्तवान् न, तस्य अन्तरङ्गतः अर्जुनस्य अन्तरङ्गं प्रति दत्तवान्। अर्जुनस्य किम् अभवत् तस्मिन् समये? विषादः। एतस्य अध्यायस्य नाम एव, प्रथम अध्यायस्य नाम एव अर्जुन विषादयोगः। विषादः अपि योगः भवति वा? इदानीं पश्यतु, अन्यत् सर्वं योगः भवति। कर्मयोगः, भक्तियोगः, ज्ञानयोगः। विषादः अपि कथं योगः भवति इत्युक्ते, विषादेन सः उत्तमं प्राप्नोति। सत्यम्। अस्माकं विषादः भवति चेत् किं भवति? निराशा भवति, कष्टं भवति, दुःखं भवति, रोदनं करोति, नेगेटिव् चिन्तनानि आगच्छन्ति, अभावात्मकं चिन्तनं करोति, भावात्मकचिन्तनं प्रति न गच्छति। किन्तु अर्जुनस्य मित्रमस्ति भगवान् कृष्णः इति कारणेन किमभवत्? सः सर्वमपि, तस्य विषादः भगवान् योगरूपेण परिवर्तनं कृतवान्। तस्यापि दुःखमेव अभवत्। सः किं किम् उक्तवान् इति वयं शृणुमः प्रथम अध्याये। अहं पलायनं करोमि, अहं सन्यासं स्वीकरोमि, मम एतत् किमपि न आवश्यकम्, एवं सर्वम् उक्तवान्। किन्तु पश्यतु,
तस्य विषादं स्वीकृत्य भगवान् यदा तस्य औषधं दत्तवान् विषादः अपि योगः अर्थमवगच्छति एक अन्यदृष्ट्या वदामः चेत् युद्धक्षेत्रे भगवान् किं कृतवान् गुरुकुलं चालितवान् सत्यं वास्तविकतया युद्धक्षेत्रे सः वेदान्तविषये पाठनं कृतवान् भवतः आत्मा एव नित्यमस्ति अन्यत् सर्वम् अनित्यमस्ति इति भारतस्य अत्युन्नतदर्शनम् इत्युक्ते वेदान्तदर्शनं तत् पाठितवान् कुत्र पाठितवान् युद्धक्षेत्रे युद्धक्षेत्रं भगवतः सान्निध्येन एक गुरुकुलं जातम् एक पठनस्थानम् अभवत् इदानीन्तनकाले वयं पश्यामः चेत् गुरुकुलमपि गुरुकुलम् इत्युक्ते इदानीन्तनकाले गुरुकुलं स्कूल् विद्यालयः अथवा यूनिवर्सिटि सर्वं युद्धभूमि जायते किल इदानीं यूनिवर्सिटि मध्ये युद्धं चलति परस्परम् अथवा स्कूल् मध्ये युद्धं चलति सर्वविद्यालयेषु युद्धं चलन्ति किन्तु भगवतः सान्निध्यं यत्र भवति ईश्वरीयसान्निध्यं यत्र भवति तत्र किं भवति युद्धभूमौ अपि शान्तिः भवति समाधानं भवति तस्मात् भगवद्गीता अस्माकं जीवने अस्ति चेत् अस्माकं गृहे अस्ति चेत् अस्माकं गृहे किं भवति शान्तिः भवति मम जीवने भगवद्गीता अस्ति चेत् अहं शान्तिम् अनुभवामि मम जीवने भगवद्गीता कथम् आगच्छति मम जीवने भगवद्गीता भवितव्या इत्युक्ते मम अन्तरङ्गे भगवतः वासः भवेत् किल मम अन्तरङ्गे दुर्योधनः एव उपविशति चेत् तस्य वाक्यमेव आगच्छति मम अन्तरङ्गे अर्जुनः अस्ति चेत् भगवतः वाक्यम् आगच्छति शृणोति सः भगवान् तु वदति भगवान् सर्वत्र वदति किन्तु श्रोतुं पात्रं भवितव्यं पात्रम् इत्युक्ते श्रोतुम् अर्हता भवेत् श्रवणार्थं श्रोतुम् अर्हता नास्ति चेत् वयं न शृणुमः एतानि सर्वाणि उत्तमानि कार्याणि लोके सन्ति किन्तु केचन जनाः शृण्वन्ति केचन जनाः न शृण्वन्ति किमर्थं भगवद्गीता अस्ति एव श्रोतुं मनः आवश्यकं किल पठितुं मनः आवश्यकं चिन्तयितुं मनः आवश्यकं केवलं शृणोति चेत् न पर्याप्तं श्रवणं प्रथमसोपानं द्वितीयं सोपानं किं मननं पठनस्य द्वितीयं सोपानमस्ति मननम् इत्युक्ते किं वयं किं श्रुतवन्तः अथवा किं पठितवन्तः सर्वं समानमेव शृणोति इत्युक्ते केवलं कर्णद्वारा शृणोति इति अर्थः न पुस्तकं दृष्ट्वा पठामः चेदपि केवलम् अवगमनमेव श्रवणमित्येव अत्र श्रवणमिति पदस्य अर्थः दृष्ट्वा पठतु अथवा शृणोतु अथवा अन्य केनापि पश्यतु कथमपि भवान् प्रथमम् अवगच्छति किन्तु तेन तस्य पठनं न समाप्तं द्वितीयं कार्यं किं मननं करणीयं यत् मया श्रुतं तत् मदीयं करणीयं मदीयम् इत्युक्ते मम कथं मम कुर्मः पुनः पुनः तस्मिन् विषये चिन्तनं करणीयम् अहं वक्तुमेव शक्नोमि किल इदानीं माला भगिनी अस्ति अहं वक्तुं शक्नोमि माला भगिनी किं शृणोति तया एव अवगन्तुं शक्यते श्रुतवती पुनः तत् मदीयं करणीयं चेत् इत्युक्ते तस्याः भवितव्यम् इत्युक्ते तया पुनः पुनः तत् श्रोतव्यं द्वितीयविषयः तृतीयविषयः अस्ति निधिध्यासनम् इत्युक्ते किं प्राक्टीस् करणीयं तस्य जीवने गीतां शृणुमः गीताविषये चिन्तयामः दुर्योधनः इव आचरामः चेत् कः लाभः कोऽपि लाभः नास्ति श्रवणम् अनन्तरं तस्मिन् विषये चिन्तनम् अनन्तरं तादृशं जीवनं लघु लघु विषयेषु परिवर्तनं करणीयं जीवने सर्वे वयं मनुष्याः मनुष्यस्य भेदः कः एकस्मिन् स्थाने असुरः एकस्मिन् स्थाने देवः मध्ये मनुष्यः इति चिन्तयतु कः भेदः
असुराः सर्वदा असमीचीनकार्याणि एव कुर्वन्ति, देवाः सर्वदा उत्तमकार्याणि एव कुर्वन्ति, तत्तु निश्चितमेव। किन्तु मनुष्यस्य कार्यं कथं? मनुष्यस्य कार्यं तस्य हस्ते अस्ति। सः असुराणां समीपमपि गन्तुं शक्नोति, देवानां समीपमपि गन्तुं शक्नोति। तदेव मनुष्यस्य वैशिष्ट्यं। तस्य हस्ते एव तद्वैभवमस्ति। असु इत्युक्ते किम्? इन्द्रियाणि। अस्माकम् इन्द्रियाणि, पञ्च इन्द्रियाणि सन्ति खलु, पञ्चकर्मेन्द्रियाणि, पञ्चज्ञानेन्द्रियाणि। किं किम् इन्द्रियं? सामान्यं नेत्रम्, अनन्तरं श्रोत्रम्, अनन्तरं नासिका, त्वक्, अस्माकं जिह्वा अथवा मुखं, पञ्चज्ञानेन्द्रियाणि। किमर्थम् इन्द्रियमिति वदामः? तेन द्वारा एव वयं विषयस्य सङ्ग्रहणं कुर्मः। यत्किमपि वयं कथं जानीमः, लोके किमपि भवतु, इदानीम् अत्र एकः चषकः अस्ति, तत्र जलमस्ति, अहं कथं चषकेन सह अथवा जलेन सह अहं कथं मम सम्बन्धं स्थापयामि? अहं पश्यामि, सत्यम्, अथवा अहं शृणोमि, एकं गीतमस्ति, मम सम्बन्धः कथं भवति? श्रुत्वा, अथवा कोऽपि मम नाम आह्वयति, श्रुत्वा, कदाचित् स्पर्शेन वयं सम्बन्धं स्थापयामः किल? विषयाः सन्ति लोके, बहवः विषयाः, किन्तु विषयाः सन्ति इति मम किमपि प्राब्लं नास्ति, मम कोऽपि प्रश्नः नास्ति। मम प्रश्नः कदा आगच्छति? विषयेण सह, विषयः इत्युक्ते कः अर्थः? किमपि वस्तु, किमपि सब्जेक्ट्, किमपि विषयः, तेन सह यदा अहं सम्बन्धं करोमि, मम सम्बन्धः भवति, तदा एव मम प्रश्नः आगच्छति, सुखं वा दुःखं वा। सत्यं? किमपि भवतु, इदानीं मेन्हाटन् मध्ये किं किं चलति अहं जानामि वा? मम कोऽपि तत्र विषयाः सन्ति एव, अथवा मार्गे किं किं चलति वयं न जानीमः, अस्माकं विषयः न। इदानीं मम गृहे किं किं चलति अहं न जानामि, तस्मिन् विषये मम कोऽपि सम्बन्धः नास्ति, किन्तु अहं दूरवाणीं करोमि गृहं प्रति, तत्रत्य विषयेण सह मम कर्णद्वारा, मम इन्द्रियद्वारा अहं यदा सम्बन्धं स्थापयामि, मयि परिवर्तनानि आगच्छन्ति। सत्यम्? एवमेव सम्पूर्णलोके बहवः विषयाः सन्ति। कुत्र अस्माभिः सम्बन्धः स्थापनीयः, कुत्र सम्बन्धः न स्थापनीयः, केन सह युद्धं करणीयं, केन सह युद्धं न करणीयं, तादृशानि कार्याणि एव गीतायां वदति। तदेव अस्माकं जीवनस्य परिवर्तनम् इति अहम् उक्तवान्। यदा वयं गीतां पठामः, अस्माकं जीवने किञ्चित् किञ्चित् परिवर्तनं भवेत्। 700 श्लोकान् अपि, 700 श्लोकान् अपि अहं जानामि, प्रतिदिनं पारायणं करोमि, जीवने किञ्चित् अपि परिवर्तनं नास्ति, कः लाभः? एतत् कार्यम् एकं टेप् रिकार्डर् अपि करोति किल? भवान् तद् ओन् करोतु, सम्यक् वदति, एकवारं वदति चेत् तत्र तिष्ठति। अस्माकं तु 10 वारं वक्तव्यं, न्यूनातिन्यूनं, तदापि प्रयोजनं नास्ति। चिन्तनं करणीयम्, एकं श्लोकमेव पठितवन्तः इति चिन्तयतु, किन्तु जीवने तत् कर्तुं प्रयत्नः करणीयः, किञ्चित् वा प्रयत्नः करणीयः। इदानीं वयम् उद्देशद्वयमस्ति अस्माकं गीतापठने। एकं संस्कृतपठनं, भाषापठनं, द्वितीयं गीतापठनं, गीतामपि वयं तेन सह अवगच्छामः। तस्मात् वयं चिन्तयामः, इदानीम् आरम्भश्लोकतः पठामः, वयं 45 निमेषं 45 मिनिट्स् वयं पठामः, 15 मिनिट्स् प्रश्नोत्तरः। ततोपि अधिकप्रश्नाः सन्ति चेत् लिखित्वा अपि प्रेषयितुं शक्यते, ईमेल् मध्ये लिखित्वा प्रेषयन्तु, अहम् उत्तरं लिखामि। इदानीं बहवः जनाः, इदानीं अहं चिन्तयामि 70% जनाः वेब्सैट् मध्ये, इत्युक्ते आन्लैन् द्वारा पठन्ति। भवन्तः अपि प्रश्नान् प्रष्टुं शक्नुवन्ति अन्ते,
अत्र केचन सन्ति ते अपि प्रष्टुं शक्नुवन्ति अथवा ये शृण्वन्ति भवन्तः अपि प्रष्टुं शक्नुवन्ति अनन्तरम् एषः एकः वर्गः इति भवतु केवलं गीताभाषणकार्यक्रमः न गतवर्षे अहं पूर्णं तादृशमेव चालितवान् किन्तु अस्मिन् वर्षे वयं किं कुर्मः इत्युक्ते एकः वर्गः इत्युक्ते प्रतिवर्ग अनन्तरम् अहं 5 प्रश्नान् प्रेषयामि भवतां कृते ये आन्लैन् द्वारा शृण्वन्ति तेषामपि अन्येषामपि भवन्तः सामान्यप्रश्नः अद्य वयं किं पठामः ततः एव प्रश्नः भवति इदानीम् अद्य बहूनि कार्याणि वयं चिन्तितवन्तः गीतायां कति श्लोकाः सन्ति सर्वं वन् वर्ड आन्सर् क्वश्चिन् इव प्रेषयामि इत्युक्ते एकवारं क्लिक् करोति चेत् पर्याप्तं किमर्थम् इत्युक्ते तत् पुनः पश्यन्ति वा इति पुनः एकवारं द्रष्टव्यं किल तदर्थमेव वयं तादृशरीत्या अपि अग्रे गच्छामः तादृशरीत्या वयं सर्वान् श्लोकान् पठामः चेत् प्रथम द्वितीय अध्यायद्वयस्य श्लोकान् यदा वयं पठामः सम्यक् संस्कृतम् अवगच्छामः केवलम् अध्यायद्वयं पर्याप्तं कारणं किम् अध्यायद्वयं तादृशरीत्या अस्माकम् एतस्मिन् पुस्तके विवरणं करोति एतत् पुस्तकं भवतां हस्ते नास्ति चेत् क्रेतुं शक्यते संस्कृतभारत्याः एव पुस्तकमस्ति आन्लैन् द्वारा अपि क्रेतुं शक्यते अत्र ये सन्ति अहं ददामि आवश्यकं चेत् पुस्तकम् आन्लैन् मध्ये क्रेतुं शक्यते तत्र भवन्तः तत् आन्लैन् बुक् स्टोर् गत्वा क्रीणातु तत्र पुस्तकं वयं क्रीत्वा पश्यामः चेदपि सम्यक् वयम् अद्य न्यूनातिन्यूनं प्रथमश्लोकः समापनीयः अस्माभिः तस्मात् वयं पठनं प्रति गच्छामः श्लोकपठनस्य सोपानानि सन्ति 5-6 सोपानानि स्टेप् सन्ति प्रथम स्टेप् अस्ति बै हार्ट् पठनं श्लोकः बै हार्ट् पठनीयः प्रथम स्टेप् तदेव द्वितीयमस्ति पदच्छेदः प्रथमं कण्ठपाठः इत्युक्ते बै हार्ट् कण्ठपाठः कण्ठे भवेत् श्लोकः द्वितीयं पदच्छेदः श्लोकः अस्ति चेत् तस्य एकैकपदम् इति पदच्छेदः करणीयः तृतीय स्टेप् अस्ति पदसंस्कारः इत्युक्ते एकं पदं स्वीकरोतु तस्य अन्त लिङ्ग वचन विभक्ति तत्सर्वं चिन्तनम् एतत् अन्तः इत्युक्ते इदानीं रामः इति अस्ति अकारान्तः अन्तः इत्युक्ते अन्ते यदक्षरम् आगच्छति तत् कविः इकारान्तः गुरुः उकारान्तः एतादृशम् अन्तः कः अनन्तरं लिङ्ग पुल्लिङ्गं वा स्त्रीलिङ्गं वा नपुंसकं वा इदानीं रामः पुल्लिङ्गं वा स्त्रीलिङ्गं वा नपुंसकं वा पुल्लिङ्ग गीता स्त्रीलिङ्ग वृक्षः पुल्लिङ्ग तदेव संस्कृतस्य भेदः वयम् अत्र पश्यामः कथम् आगच्छति लिङ्ग वचनम् एकवचनं वा द्विवचनं वा बहुवचनं वा संस्कृतस्य एकं वैशिष्ट्यमस्ति द्विवचनम् इति एकवचनमस्ति संस्कृते अन्यभाषासु एकवचनं बहुवचनमेव अत्र तु द्विवचनमस्ति इत्युक्ते रात्रिः दिवा अथवा पुरुषः स्त्री अथवा सुखं दुःखम् एतादृश बहूनि कार्याणि वक्तव्यानि सन्ति द्वन्द्वौ तस्मात् एकं वचनमपि ते स्थापितवन्तः द्विवचनम् इति तदपि तस्य एकं वैशिष्ट्यम् अन्त लिङ्ग वचन विभक्ति इत्युक्ते केसस् इङ्ग्लिश् मध्ये यदा वयं वदामः केस् इति वदामः किल इदानीं रामः रामास् इति रामस्य षष्ठीविभक्ति एवम् एकैकविभक्ति 7 विभक्तयः सन्ति विभक्तिविषये किञ्चित् ज्ञानम् अन्तलिङ्गविभक्तिवचन एतादृशज्ञानमेव पदसंस्कारः इति वदति अनन्तरं सुबन्धं तिङन्तम् इति अस्ति क्रियापदं नामपदम् इति क्रिया इत्युक्ते वर्ब् नामपदं नौन् एतत् कीदृशं पदमस्ति तादृश किञ्चित् ज्ञानम् अनन्तरं पदसंस्कार अनन्तरं पद अर्थः एकैकपदस्य अर्थः इदानीं गच्छति इत्युक्ते कः अर्थः
एतादृश अर्थज्ञानम् आवश्यकम् अनन्तरं सामान्य अर्थः तस्य अन्वयः पदार्थानन्तरम् अन्वयः अन्वयः इत्युक्ते श्लोके विद्यमानपदानि श्लोके विद्यमान पद्यरूपेण विद्यमानानि पदानि गद्यरूपेण लेखनीयम् अवगच्छति प्रोस् आर्डर् मध्ये करणीयं पोयट्री अस्ति एतत् सर्वं पोयटिकल् आर्डर् मध्ये यदस्ति तत् स्वीकृत्य प्रोस् आर्डर् मध्ये करणीयं तस्य नाम एव अन्वयः अनन्तरं व्याख्यानम् एतदेव पाठनस्य रीतिः एवं 5-6 स्टेप् अस्माभिः द्रष्टव्यं प्रथम स्टेप् अस्ति कण्ठपाठं पठनीयं प्रथमश्लोकः अस्ति कः उक्तवान् पश्यतु धृतराष्ट्र उवाच वदतु धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामका पाण्डवाश्चैव किमकुर्वत सञ्जय इदानीम् एतत् बै हार्ट् पठनीयं किन्तु अस्माकं समयः न्यूनः इति कारणेन स्वयं पठन्तु एकसप्ताहस्य समयः अस्ति वयम् अग्रे गच्छामः मिलित्वा एकवारं वदामः दृष्ट्वा वदति चेदपि चिन्ता नास्ति धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामका पाण्डवाश्चैव किमकुर्वत सञ्जय वयं संस्कृतं पठामः इति कारणेन उच्चारणसमये अपि किञ्चित् चिन्तनं करणीयं जनाः ट्यून् निमित्तं भिन्नभिन्नरीत्या उच्चारणं कुर्वन्ति चिन्ता नास्ति ते तत् कुर्वन्तु किन्तु अस्माकम् इदानीं पठामः किल सञ्जय इति नास्ति सञ्जय इति तत्र फुल् स्टाप् एव सञ्जय इति वदति चेत् स्त्रीलिङ्गे भवति तस्मात् सञ्जय इति सम्बोधना अस्ति एकम् आह्वयति सञ्जय इति कुत्र अस्ति वयम् अवगच्छामः एकम् आह्वयति हे सञ्जय इति अस्ति तस्मात् तादृशं किञ्चित् अवगत्य वयम् उच्चारणं कुर्मः द्वितीय स्टेप् अस्ति पदच्छेदः एकैकपदं करणीयं कदाचित् मिलित्वा लिखति किल तद् पदच्छेदं कुर्मः वयं कृत्वा पठामः प्रथमम् अस्ति धर्मक्षेत्रे एकमेव पदं तत्र धर्मः क्षेत्रम् इति नास्ति एकं पदमेव धर्मक्षेत्रे अनन्तरं कुरुक्षेत्रे समवेताः पश्यतु समवेता इति अस्ति तत्र विसर्गः आगच्छति समवेताः अनन्तरं युयुत्सवः एकमेव पदम् अत्र सर्वं पदमेव लिखितमस्ति धर्मक्षेत्रे कुरुक्षेत्रे समवेताः युयुत्सवः मामकाः पश्यतु अग्रिममस्ति पाण्डवाश्चैव इति अस्ति तत्र पदच्छेदं करणीयं किं भवितुमर्हता अस्ति पाण्डवाः च एव पश्यतु त्रीणि पदानि सन्ति पाण्डवाः च एव पाण्डवाश्चैव पाण्डवाः च एव वयम् अन्यासु भाषासु अपि वयं जानीमः सन्धि इति वदति किल मिलित्वा आगच्छति चेत् सन्धि भवति च एव चैव पाण्डवाः च एव पाण्डवाश्चैव अनन्तरं किम् अकुर्वत कथं पदं किम् अकुर्वत पश्यतु किम् अकुर्वत मा इति आगच्छति किम् अकुर्वत सञ्जय इदानीं पदच्छेदः अभवत् वदामः धर्मक्षेत्रे कुरुक्षेत्रे समवेताः युयुत्सवः मामकाः पाण्डवाः च एव किम् अकुर्वत सञ्जय इदानीं पदच्छेदः तु जातः तृतीयमस्ति पदसंस्कारः पदसंस्कारः इत्युक्ते एकैकस्य अत्र पुस्तके सम्पूर्णतया लिखितमस्ति प्रथमं पुस्तकं दृष्ट्वा वदतु किन्तु अग्रे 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 अस्माभिः स्वयं तद् वक्तुं शक्यते प्रथमं पश्यामः इदानीं धर्मक्षेत्रे पुल्लिङ्ग सप्तमी विभक्ति उत्तमम् अकारान्त वा पुल्लिङ्गं वा इदानीं चिन्तनं करणीयम्
क्षेत्रम् इति पदं पुल्लिङ्गं वा नपुंसकं वा? नपुंसकं वा? तस्मात् नपुंसकलिङ्गे अस्ति. अम् इति आगच्छति चेत् सामान्यतया नपुंसकलिङ्गम्. हा इति आगच्छति पुल्लिङ्गे, सर्वत्र नास्ति, 80% एवमेव. हा इति आगच्छति चेत् पुल्लिङ्गः, इ आगच्छति स्त्रीलिङ्गः, अम् आगच्छति नपुंसकम्. अन्यथा वयं मध्ये मध्ये पश्यामः. इदानीं धर्मक्षेत्रम् इति प्रथमं पदं. धर्मक्षेत्रम् इति अस्ति, तस्य सप्तमी विभक्ति अस्ति धर्मक्षेत्रे किल. इदानीं मन्दिरं मन्दिरे, मुखं मुखे, मस्तकं मस्तके, एतादृशरीत्या वयं वदामः. गृहं गृहे किल. गृहे बालकः अस्ति, गृहे पिता अस्ति, एवमेव धर्मक्षेत्रे. द्वितीयं कुरुक्षेत्रमपि तदेव. नपुंसकलिङ्गं द्वितीय सप्तमी विभक्ति एकवचनं, सप्तमी विभक्ति एकवचनं भवति. अनन्तरं समवेताः किं भवति? समवेताः उत्तमं. सर्वे इति अर्थः. पुल्लिङ्ग अस्ति बहुवचनं. समवेतः इति एकवचने, समवेताः इति बहुवचने. रामः रामाः, तादृशरीत्या. एतत् अग्रे अग्रे वयं सम्यक् अवगच्छामः. इदानीं चिन्तां न करोतु, न अवगच्छति चेत्. युयुत्सवः, युयुत्सुः इति अस्ति पदम्. उकारान्तपदमस्ति. गुरुः गुरुः गुरु गुरवः. युयुत्सुः युयुत्सवः इत्युक्ते उकारान्त पुल्लिङ्ग बहुवचनम्. एतादृशं किञ्चित् ये जानन्ति ते वदन्तु, इत्युक्ते नो चेत् कष्टं भवति अग्रे. उकारान्त पुल्लिङ्ग बहुवचनम्. अनन्तरं मामकाः, सामान्यं पदमेव. अकारान्त पुल्लिङ्ग बहुवचनम्. पाण्डवाश्चैव, पाण्डवाः च एव, पाण्डवाः अकारान्त पुल्लिङ्ग बहुवचनं. च इत्युक्ते अव्ययम् इति वदति संस्कृते. अव्ययम् इत्युक्ते कुत्रापि भेदः न आगच्छति. एकवचने अपि द्विवचने अपि बहुवचने अपि प्रथमा द्वितीया सर्वविभक्तिषु सर्वत्रापि समानं रूपं भवति. वचनत्रये अपि सप्तविभक्तिषु अपि सर्वस्थानेषु अपि समानरीत्या भवति इति कारणेन तस्य नाम अव्ययं. भेदः न आगच्छति, तस्य भिन्नं भिन्नं रूपं नास्ति. तदेव च. यत्र कुत्रापि च अस्ति च एव. एकः चेदपि च, द्वौ अपि च, त्रयः चेदपि च. एवमेव एव, तदपि अव्ययमस्ति. एव इत्यपि अव्ययं, च इत्यपि अव्ययमस्ति. अनन्तरं किम् अकुर्वत. किम् इति कथम् आगच्छति? किं मकारान्त सर्वनामशब्दम् इति वदति. सर्वनाम इत्युक्ते नौन् मध्ये वयं हि षि इत्यस्य किं वदामः? प्रोनौन्. तादृशमेव अत्र सर्वत्रापि किम् इति वक्तुं शक्नोति. तस्मात् तस्य नाम नास्ति किल, तत्र नामस्थाने उपयोगं करोति. तदेव किं सर्वनामशब्दः, सर्वनाम अपि उपयोगं करोति. नपुंसकलिङ्ग द्वितीय एकवचनं. सञ्जय, अहम् उक्तवान् सञ्जय सम्बोधनप्रथमा. सम्बोधनप्रथमा इति एकं पृथक् आगच्छति. यद् आह्वयति तत् सम्बोधनं करोति, तस्य नाम सम्बोधनप्रथमा. अनन्तरं कुरुक्षेत्रे अभवत्, युयुत्सवः अभवत्, पाण्डवाः अभवत्, एव अभवत्. अकुर्वत इति एकमस्ति, तत् क्रियापदमस्ति. अकुर्वत इति किमस्ति? क्रियापदम्. एतस्मिन् श्लोके क्रियापदं किम्? अकुर्वत. तावद्वा अवगच्छामः. अकुर्वत इति क्रियापदमस्ति. अकुर्वत इति लङ् लकारे अस्ति. लङ् इत्युक्ते पास्ट् टेन्स्, भूतकालस्य पास्ट् टेन्स् लकारः अस्ति अकुर्वत. तदपि किञ्चित् वयम् अधिकम् अग्रे अग्रे पठामः. आत्मनेपदी धातुः अस्ति. कुत्रचित् परस्मैपदी भवति, आत्मनेपदी भवति. मार्गे मार्गे यदा भिन्नं भिन्नं श्लोकं स्वीकुर्मः वयम् एकैकं विषयं स्वीकृत्य पठामः. तत्र आत्मनेपदी किं, परस्मैपदी किम्, उभयपदी किं, वयम् अग्रे पश्यामः. तत्र
आत्मनेपदी धातुः तस्य लङ् लकारः इत्युक्ते भूतकाललकारः पास्ट् टेन्स् लकारः तस्य अकुर्वत इति रूपम् आगच्छति भवतु। इदानीं वयं पदसंस्कारं कृतवन्तः। एकैकपदस्य सामान्य अर्थः इत्युक्ते अन्यभाषायां वयम् अस्माकं मातृभाषायां वा आङ्ग्लभाषायां भवन्तः चिन्तयन्तु कः अर्थः इति। धर्मक्षेत्रे कः अर्थः? तस्मिन् इन् धर्मक्षेत्र इत्यर्थः। धर्मक्षेत्रे एक कुरुक्षेत्रे इन् कुरुक्षेत्र। कुरुक्षेत्रस्य विशेषणमस्ति धर्मक्षेत्रं। विशेषणं विशेष्य कुरुक्षेत्रम् इति एकं स्थानं वयं जानीमः। कुत्र अस्ति कुरुक्षेत्रम्? उत्तरभारते अस्ति। दिल्ली समीपे हरियाणा प्रान्ते कुरुक्षेत्रम् इति एकं स्थानमस्ति। इदानीमपि अस्ति कुरुक्षेत्रम् इति एकं स्थानं। तत्र इदानीमपि एकं स्थानं ते प्रदर्शयन्ति। अत्रैव महाभारतयुद्धम् अभवत्, ब्रह्मकुण्ड अत्र अस्ति, तदस्ति, अन्यदस्ति, सर्वं हिस्टोरिकलि पश्यामः चेत् सर्वमपि तत्र अस्ति। अत्र भिन्नभिन्न अर्थाः सन्ति, किन्तु सामान्य एक अर्थे कुरुक्षेत्रम् इत्युक्ते एकं स्थानं। तत् कीदृशं स्थानमस्ति? धार्मिकक्षेत्रमस्ति। इदानीन्तनयुद्धभूमिः नास्ति। रात्रि गत्वा युद्धं न करोति तत्र, अथवा यस्य हस्ते आयुधं नास्ति तस्य मारणं न करोति। अवगच्छति? इत्युक्ते धार्मिककार्याणि एव तत्र चलन्ति। तादृशं क्षेत्रं धर्मक्षेत्रे कुरुक्षेत्रे समवेताः इत्युक्ते मिलितवन्तः। ते मीट् कृतवन्तः, तत्र सर्वे मिलितवन्तः, तदेव सम्मिलिताः समवेताः। युयुत्सवः सामान्य मीनिङ्ग्। युयुत्सु इत्युक्ते युद्धं कर्तुं यस्य इच्छा अस्ति सः युयुत्सु। अवगच्छति? पिपासु पानं कर्तुं यस्य इच्छा अस्ति सः पिपासु। एकरूपमस्ति संस्कृतस्य। जिज्ञासु अर्थः कः? ज्ञातुं यस्य इच्छा अस्ति सः जिज्ञासा। सा जिज्ञासा यस्य अस्ति जिज्ञासु। युयुत्सुः इत्युक्ते युद्धं कर्तुम् इच्छन्तः जनाः। ये युद्धं कर्तुम् इच्छन्तः जनाः ते। अनन्तरं मामकाः मम जनाः इत्यर्थः। मामकाः मम जनाः। धृतराष्ट्रः वदति इति कारणेन कौरवाः। धृतराष्ट्रः मामकाः इति वदति कस्य विषये? कौरवाणां विषये। मामकाः कारणं किम्? अग्रिमपदं पश्यतु, पाण्डवाः। कौरवाः इति अत्र वदति चेत् मामकाः पाण्डवाः भवन्ति स्म, किन्तु न उक्तवान् मामकाः पाण्डवाः किम् अकुर्वत। पास्ट् टेन्स् अस्ति, अहम् उक्तवान्। किम् अकुर्वत, किं कृतवन्तः? किं कृतवन्तः इत्युक्ते कः अर्थः? पास्ट् टेन्स् मध्ये अस्ति। ते इदानीं किं करोति इति न, ते किं किं कृतवन्तः। कुत्र? धर्मक्षेत्रे कुरुक्षेत्रे। सञ्जयं पृच्छति, हे सञ्जय, सामान्य अर्थं वदामि, हे सञ्जय, धर्मक्षेत्रे कुरुक्षेत्रे मिलितवन्तः सम्मिलिताः युद्धं कर्तुम् इच्छया मिलितवन्तः। मम जनाः पाण्डवाः किं कृतवन्तः? एकवारं वदतु कः अर्थः इति। ट्रै करोतु, संस्कृतेन वक्तुं। धर्मक्षेत्रे हे सञ्जय, धर्मक्षेत्रे कुरुक्षेत्रे युद्धं कर्तुम् इच्छया मिलितवन्तः मम जनाः पाण्डवाः किं कृतवन्तः, किम् अकुर्वत, किं कृतवन्तः। एतदेव तस्य सामान्य अर्थः। एतावत् पर्यन्तं पठनमस्ति। किमस्ति? अस्माकम् एकं भाषापठनमस्ति। इतोपि तस्मिन् विषये चिन्तनमेव गीता। अवगतम्? एतावत् पर्यन्तं पठनं लाङ्ग्वेज् पठनं, किन्तु अग्रिमं चिन्तनं भगवद्गीताचिन्तनमस्ति। तद् केवलं मम चिन्तनं न, भवतां सर्वेषां चिन्तनं भवेत् तत्र। तदर्थमेव अहम् उक्तवान् मननं करणीयम्। एतावत् अवगच्छति, अग्रे मननं करणीयं। किञ्चित् मात्रेण वयं चिन्तयामः।
इदानीं पश्यतु एकैकपदं स्वीकरोतु तस्य एव व्याख्यानं यथेष्टं वयं चिन्तयितुं शक्नुमः प्रथमपदमस्ति धर्मक्षेत्रे किल द्वयं करोतु धर्मः क्षेत्रं किल धर्मः इत्युक्ते कः एतदेव चिन्तनं धर्मः इत्युक्ते कः भवन्तः वदन्तु धर्मः इत्युक्ते किम् अन्ये भाषया वदतु चिन्ता नास्ति सत्यं धर्म केवलं सत्यमेव धर्मः वा सत्यं धर्म उत्तमम् अनन्तरं सामान्य अर्थे धर्मः इत्युक्ते किम् इदानीं पश्यतु उत्तममेव धर्मः इति वदति उत्तमं सर्वं धर्मः भवति वा कष्टं भवति अतः उत्तमम् एव धर्मः न कदाचित् इदानीं पश्यतु उत्तमम् इति वक्तुं शक्यते किन्तु तद् भिन्नमपि भवति किल एकस्य शरीरे किं वदामि व्रणं करोति तद् उत्तमं वा अधमं वा अधमं किन्तु एकः डाक्टर् करोति चेत् उत्तमं किल किं कर्म इति वयं वक्तुं न शक्नुमः तत्र उत्तमं किम् अधमं किम् इति अस्माकं चिन्तनमेव अवगच्छति उत्तमम् इति केवलं वक्तुं न शक्यते एतत् अस्माभिः सर्वे जानन्ति इदानीम् एकैकं स्वीकरोतु रमेशजी जानाति भवतः धर्मः कः भवान् जानाति वा न वा जानाति सामान्यतया जनाः स्वयं जानन्ति मम धर्मः कः इति किन्तु स्वयं जनाः किं कुर्वन्ति अहं न जानामि इति अभिनयं करोति कथम् अभिनयं करोति एकैक अज्ञानेन एकैककारणं तस्य उपरि स्थापयति इदानीं पश्यतु अहं सब्वे मध्ये उपविशन् अस्मि मेन्हाटन् गन्तुम् एकः भिक्षुकः मम पुरतः आगच्छति सः हस्तप्रसारणं करोति प्रथमं मम मनसि आगच्छति किमपि दातव्यम् आगच्छति वा न वा प्रथमम् आगच्छति एव किन्तु वयम् अनन्तरम् एकैकव्याख्यानं कुर्मः किल किमर्थं सम्यक् आरोग्यमस्ति किमर्थमहं ददामि किल वयं वदामः किल तदा भवान् चिन्तयति तस्य धर्मं भवान् चिन्तयति वा भवतः धर्मं चिन्तयति वा तेन किं करणीयम् इति भवान् चिन्तयति भवान् किं करणीयम् इति भवान् चिन्तयतु अवगच्छति वयं सर्वदा एवमेव चिन्तयामः तेन किं करणीयमासीत् तस्य सम्यक् आरोग्यमस्ति कार्यं करोतु किल अथवा किमपि वयम् एतादृशव्याख्यानं कृत्वा तस्मै न दद्मः लघु लघु विषयान् उक्तवान् किमपि गृहे किमपि उत्तमकार्यं चलति गृहे किं वदामि किमपि उदाहरणार्थं किमपि करणीयम् इति अस्ति प्रथमं वयम् अवगच्छामः तद् मया करणीयं कार्यम् इति अवगच्छामः किन्तु मन्दं मन्दं वयं किं कुर्मः व्याख्यानानि कृत्वा ततः दूरं गच्छामः मम धर्मः नास्ति इति स्वयं स्थापयति किन्तु स्वधर्मं स्वयम् अवगच्छति वा न वा अवगच्छति तावत् सरलमेव धर्मः किन्तु न अवगच्छति चेत् अस्माकम् आचार्याः यथेष्टम् अर्थं यच्छन्ति तदेव प्रथमम् अन्तरङ्गे एव तदर्थम् आगच्छति एतादृशग्रन्थस्य पठने अन्तरङ्गतः आगच्छति अर्थः किन्तु तद् नास्ति इति चिन्तयतु बहुकालपर्यन्तं वयम् एवमेवं कृतवन्तः इति कारणेन वयं न अवगच्छामः इदानीं तदानीं किं करणीयम् आचार्याः किं वदन्ति धर्मविषये यथेष्टं व्याख्यानमस्ति धृति क्षमा दमः अस्तेयं शौचम् इन्द्रियनिग्रहं धीः विद्या सत्यम् अक्रोधं दशकं धर्मलक्षणम् एतद् दशकार्याणि कुत्र सन्ति तत्र धर्मः अस्ति धृति इत्युक्ते किं स्थिरता अस्माकं बहु दोषः कः स्थिरता नास्ति कस्मिन्नपि विषये स्थिरता नास्ति प्रातःकाले अहमेव एकनिश्चयं स्वीकरोमि सायङ्काले अहं परिवर्तयामि किल कः एतत् उक्तवान् भवान् एव उक्तवान् प्रातःकाले अहं प्रातःकाले
श्वः आरभ्य 5 वादने उत्तिष्ठामि एव इति अहं निश्चयं कृतवान्। अनन्तरं प्रातःकालः यदा भवति अहमेव निश्चयं करोमि किं 6 वादने भवतु किम् अस्ति, एकदिने अहं 6 वादने उत्तिष्ठामि इति कारणेन सूर्यः पतति वा न, स्वयमेव किमपि किमपि व्याख्यानं कृत्वा वयं ततः परिवर्तयामः। सत्यं तदेव धृति। अहं सामान्य अर्थम् उक्तवान्, एवं सर्वं न, तस्य बहु व्याख्यानमस्ति। क्षमा सर्वे जानन्ति, क्षमा। दमः इन्द्रियनिग्रहः, अस्तेयं धृति क्षमा दम अस्तेयम् इत्युक्ते अन्यस्य किमपि न स्वीकरणीयम्, अन्यस्य किमपि चौर्यं न करणीयम्। वयं चौर्यम् इत्युक्ते तदेव एक सब्जेक्ट् अस्ति, वयम् अग्रे कदापि चिन्तयामः चौर्यमेव बहुविधमस्ति किल, वयं चिन्तयामः इदानीं वयं चौर्यं न कुर्मः इति, किन्तु स्वस्य उपभोगाय किम् आवश्यकं ततोपि अधिकं भवान् यत् स्वीकरोति सर्वमपि चौर्यमेव। वयं सर्वे कति बेङ्क् मध्ये स्थापितवन्तः किल, कति अन्य स्थानेषु स्थापितवन्तः इत्युक्ते चौर्यम् इत्युक्ते कः अर्थः, भवान् एकत्र धनं सम्पाद्य भवान् स्थापयति चेत् किं भविष्यति, अन्ये एकत्र एकः दारिद्र्यम् अनुभवति। एतद् एकोनामिक्स् मध्ये एकः नियमः अस्ति किल, भूमि एक बेलेन्स् अस्ति तस्य। इदानीम् अमेरिकायां वयं सुखेन वासं कुर्मः इति कारणेन आफ्रिकायां जनाः कष्टम् अनुभवन्ति। भूमिमध्ये यावत् आवश्यकं तावत् ईश्वरेण दत्तम्। ईश्वरः इत्युक्ते कोऽपि बिसिनेस् न, इत्युक्ते या शक्तिः अस्ति सा शक्ति अत्र जीवनं कर्तुं यद् आवश्यकं तत् स्थापितवती अस्ति। किन्तु किं कुर्मः, केचन जनाः ततः चौर्यं कृत्वा स्थापयन्ति। के चौर्यं कुर्वन्ति, के किञ्चित् अधिकं बुद्धिमन्तः इति स्वयं चिन्तयन्ति। ते सर्वदा पश्यतु कृषकाः कथं जीवनं कुर्वन्ति। ग्रामेषु अस्माकं सर्वेषां स्वस्य ग्रामे एकं कृषकं मनसि चिन्तयतु। कृषकः इत्युक्ते फार्मर्, सः कथं जीवनं करोति, प्रातरारभ्य सायङ्कालपर्यन्तं सम्यक् कार्यं कृत्वा तस्य कृते यावत् मिलति तेन जीवनं करोति किल। सः अधिकं न सम्पादयति, अधिकं न स्थापयति, तस्य अधिकरोगाः अपि न सन्ति, सः सुखेन जीवनं करोति। वयं सर्वे कियत् सम्पाद्य स्थापितवन्तः, इन्शुरेन्स् मध्ये कियत् दद्मः, प्रतिदिनं डाक्टर्स् अपायिण्ट्मेण्ट् एव किल, कस्य डाक्टर्स् अपायिण्ट्मेण्ट् नास्ति अस्माकं मध्ये। एतत् भारते सर्वे डाक्टर्स् अपायिण्ट्मेण्ट् स्वीकृत्य जीवनं करोति वा। अहं समीपकाले दृष्टवान्, 80 वयः अस्ति मम मातुः, प्रथमवारं चिकित्सालयं गतवती इदानीं। तदपि अत्यन्तं कष्टम् अभवत् तस्य, तेन कारणेन 80 वयसि सः कदापि चिकित्सालयमेव न दृष्टवन्तः। सुखेन जीवनं कुर्वती अस्ति। इत्युक्ते यदा यदा अस्माकं भयम् अधिकं भवति तदनुसृतम् अस्माकं रोगाः अपि भवन्ति अथवा जीवनमपि तादृशं गच्छति। धृति क्षमा दमः अस्तेयम् इत्युक्ते तदेव, अस्तेयं धृति क्षमा दमोस्तेयं, शौचं शुद्धि, इन्द्रियनिग्रहम्, अस्माकम् इन्द्रियाणां कण्ट्रोल्, इन्द्रियनिग्रहः, धीः बुद्धि, विद्या ज्ञानं, सत्यम् इत्युक्ते ट्रूत्, अक्रोधं, क्रोधं न भवेत्, क्रोधं विना। एतत् सर्वं धर्मलक्षणमस्ति, एतत् सर्वमस्ति सः धार्मिकः। किं किम् इति वयम् अग्रे अपि चिन्तयितुं शक्नुमः। अथवा धर्मो रक्षति रक्षितः अन्यर्थः, यत् सर्वं मम व्याख्यानं न, अस्माकं ग्रन्थेषु सन्ति। धर्मो रक्षति रक्षितः इत्युक्ते कः अर्थः, यस्य धर्मस्य रक्षणं भवान् करोति सः धर्मः भवन्तमपि रक्षति इत्युक्ते कः अर्थः, यस्य धर्मस्य रक्षणं करोति इत्युक्ते पश्यतु, इदानीं चिन्तयतु, कुटुम्बम् इति अस्ति अस्माकं गृहं, कुटुम्बधर्मस्य रक्षणं भवान् करोति चेत् भवतः रक्षणं कुटुम्बं करोति। अवगच्छति, कुटुम्बधर्मः इत्युक्ते कः, एकगृहमस्ति, पिता माता पुत्रः पुत्री पितामहः पितामही, एकैकस्य धर्मं करोति इति चिन्तयतु। गृहे पिता पितुः धर्मं करोति, माता मातुः धर्मं करोति,
पुत्रः पुत्रस्य धर्मं करोति, गृहं गृहम् इव तिष्ठति, सत्यं। किन्तु पिता मातुः धर्मं करोति, माता पुत्रस्य धर्मं करोति, पुत्री मातुः धर्मं करोति चेत् गृहं गृहं भवति वा? न। तस्मादेव अद्य पश्यतु, धर्मो रक्षति रक्षितः अहम् उक्तवान् खलु। पितामहाः अस्माकं गृहे कुत्रापि सन्ति वा? गृहरक्षणं न कृतवन्तः, ते अपि न कृतवन्तः। ते किं कृतवन्तः तस्मिन् समये? गृहम् इति न चिन्तयन्, तेषां पितामहाः ये आसन् तेषां विषये चिन्तनं न कृतवन्तः। मम पुत्रः, पुत्रस्य पठनं, पुत्रस्य कृते धनं, पुत्र किमपि करोति इति विचिन्त्य सर्वं तत्र कृतवन्तः। अन्ततो गत्वा पुत्रः अपि किं करोति, तस्य पुत्रस्य कृते करोति। कोऽपि भेदः तत्र नास्ति। गृहस्य भिन्नभिन्नरीत्या एतत् द्रष्टुं शक्नुमः। लोके यत्र कुत्रापि पश्यतु वयम् एतत् द्रष्टुं शक्नुमः। गृहम् इति अहम् एकम् उदाहरणम् उक्तवान्, कारणं लोके अद्य नाशः भवति इति अत्यन्तम् उत्तम एक सिस्टम् अस्ति गृहम्। यूरोपियन् जनानां कृते भारतीयैः किमपि दातुं शक्यते चेत् एतत् एकमेव दातुं शक्नुमः। अन्यत् किमपि अस्माभिः करणीयं नास्ति, अन्यत् सर्वं वयं कूली एव किल। वयं सर्वे अत्र किं कुर्मः? वयं तेषां ते किं कार्यं वदन्ति तत् कार्यं कुर्मः। भारतस्य सम्भावना किम् अस्ति? कुटुम्बम् इति सङ्कल्पः। यूरोपियन् राष्ट्रेषु कुत्रापि कुटुम्बं नास्ति। तेन कारणेन पश्यतु, तेषां कम्प्लीट् एकोनामिक्, तेषाम् आर्थिकव्यवस्था भवतु अथवा तेषां सामाजिकव्यवस्था भवतु, व्यवस्था इत्युक्ते सेटप्, तेषां सर्वमपि कष्टं जायमानमस्ति। सत्यं, भवन्तः स्वयं चिन्तयन्तु। किन्तु कुटुम्बम् इति एकम् अत्र अस्ति इति चिन्तयतु, कुत्र गच्छति एतत् सिस्टम्? अद्य किमर्थं गल्फ् राष्ट्रान्, अरब् राष्ट्राणि अग्रे आगच्छन्ति? तेषां कुटुम्बव्यवस्था अस्ति। ते तद् भारतमागत्य पठितवन्तः पर्शियातः, किन्तु ते अद्य तेषां जीवने कुटुम्बव्यवस्थां ते पालयन्ति। तेन कारणेन किम् अभवत्? अन्य सर्वसमाजस्य उपरि ते गच्छन्तः सन्ति। अस्माकं जन्मना हिन्दुधर्मस्य कुटुम्बव्यवस्था आसीत्, वयं समूलं नाशं कुर्मः अद्य। अत्र पश्यतु, अत्र एकैकगृहं पश्यतु, कथं वयं गच्छामः अग्रे न जानामि। वयं किं चिन्तयामः इत्येव वयं वक्तुं न शक्नुमः। किमपि व्याख्यानं कुर्मः वयं तत् कुर्मः, एतत् कुर्मः, सर्वे स्वनेत्रयोः उपरि पश्यन्ति। 16 वयः भवति, पुत्रः अन्यत्र गच्छति, दृष्ट्वापि न पठति, अनुभूय अपि न पठति। स्वयं कष्टम् अनुभूय अपि वयम् एतत् व्याख्यानं कृत्वा उपविशामः। तदेव एकैकव्यवस्था, तदेव धर्मो रक्षति रक्षितः। तस्य धर्मस्य, कुटुम्बधर्मस्य एतत् कुत्रापि अन्वयं कर्तुं शक्नुमः। एतत् कौण्डी अस्ति, किं कौण्डी अस्ति? एतत् कौण्डी नास्ति, क्यून्स् कौण्डी। भगिनी तत्र वासं करोति कारणेन उक्तवती, कौण्डी वा क्यून्स् कौण्डी वा किमपि भवतु, कौण्डी कृते एकः धर्मः अस्ति किल। किं किं करणीयं कौण्डी मध्ये उक्तमस्ति। अत्रत्य लैब्ररी अथवा तत्रत्य मार्गाः, तत्रत्य किं टाक्स् दानं किल, बहु एतत् तस्मिन् कौण्डी मध्ये विद्यमानाः जनाः तत् न कुर्वन्ति चेत् कौण्डीनाशः भवति। कौण्डी एव पुनः राज्यं भवति, राज्यमेव पुनः राष्ट्रं भवति किल, कुटुम्बमेव कौण्डी भवति। तदर्थमेव अहं ततः आरभ्य उक्तवान्, समग्रराष्ट्रस्य रक्षणं करणीयं चेत् स्वस्य धर्मस्य पालनं करणीयं। राष्ट्रस्य रक्षणं कर्तुं किमपि करणीयं नास्ति। भवान् भवतः धर्मपालनं करोतु, भवतः धर्मपालनं भवान् करोति, राष्ट्रं स्वयमेव सम्यक् भवति इत्यर्थः। तद् भिन्नं भिन्नं वयं वक्तुं शक्नुमः। अथवा वृक्षाः सन्ति, वृक्षाणां छेदनं करोति इति चिन्तयतु। वयं वृक्षाणां छेदनं कुर्मः, किं भविष्यति? वनं नास्ति, वृष्टिः न आगच्छति किल। इदानीं भारते पश्यतु, वृष्टिसमयः इदानीं, किन्तु कुत्रापि वृष्टिः नास्ति इति वदति।
प्रतिवर्षमेव उष्णम् अधिकमधिकम् आगच्छति. किं कारणं? विद्यमानान् वृक्षान् सर्वान् स्वीकृतवन्तः. अनन्तरं नदीतः सर्वं सैकतं स्वीकृत्य गृहनिर्माणं कृतवन्तः. इदानीं गृहस्य अन्ते अपि उपवेष्टुं न शक्यते, बहिः अपि न शक्यते. कारणम् अहं वदामि कथं नदीतः सर्वम् इदानीम् अद्य समयः नास्ति. नदीं मारणं कथं करोति? नदीनां हननं करोति, मारयति नदीं. प्रति नदीं कथं मारयति इति वयम् अन्ये एकस्मिन् दिने चिन्तयामः. एवं बहुविधकार्याणि सन्ति. तस्य नाम एव धर्म. द्वितीयं पदमस्ति क्षेत्रं. क्षेत्रम् इत्युक्ते शरीरम् इत्यर्थः. क्षेत्रम् इत्युक्ते अस्माकं शरीरम् इत्यर्थः. धर्मक्षेत्रम् इत्युक्ते शरीरम् इति केवलम् अर्थः न, फील्ड् इति अन्य अर्थः अस्ति. क्षेत्रम् इत्युक्ते फील्ड् इत्युक्ते एतत् धान्यं स्थापयति तादृश फील्ड् इत्यपि अर्थः अस्ति. तत् कः सम्बन्धः शरीरस्य क्षेत्रस्य? कः सम्बन्धः? भूमेः. भूमिमध्ये भवान् एकं बीजम्, एकं सीड् स्थापयतु, तत्र किम् आगच्छति? तत् सस्यं भवति, अनन्तरं वृक्षः भवति, अनन्तरं फलानि आगच्छति. सत्यं? केवलम् एकं सीड् स्थापयतु, तत्र जलं ददातु, यद्यद् दातव्यं ददातु, तद् वर्धनं प्राप्नोति. समानमेव एतस्मिन् शरीरे. शरीरं नास्ति चेत् एतत् न चलति. तस्मादेव केवलम् आत्मा अस्ति चेत् कर्तुं न शक्नुमः. शरीरम् अस्माकं कृते अस्ति. तेन कारणेन वैभवं किं? भवान् एकं चिन्तनं तत्र स्थापयतु. अन्तरङ्गे प्रातःकाले एकं चिन्तनं स्थापयतु. किं भविष्यति? चिन्तनं महावृक्षः भवति किल? ततः बहु फलम् आगच्छति. तदा उत्तमं चिन्तनं स्थापनीयं वा अधमं चिन्तनं स्थापनीयं वा इति स्वयमेव निश्चयं करोतु. तदेव सः उक्तवान्, धर्मक्षेत्रे धार्मिकक्षेत्रम् अस्ति चेत् उत्तमं चिन्तनमेव भवति अन्तरङ्गे. कदा एतद् भविष्यति? कुरुक्षेत्रे. कुरु इत्युक्ते कः अर्थः? एकमहम् उक्तवान् कुरुक्षेत्रमिति, किन्तु अन्य एकः अर्थः अस्ति. कुरु इत्युक्ते करोति इत्यर्थः, डु इत्यर्थः, किमपि कर्म. यदा भवान् किमपि कार्यं करोति तस्मिन् समये एव अन्तरङ्गे धर्म अधर्मयोः मध्ये युद्धं चलति. मृदा शयनं करोति चेत् निद्रां करोति चेत् किमपि कष्टं नास्ति किल? किन्तु निद्रां कर्तुं न शक्नुमः. एकसमयानन्तरम् उत्थातव्यमेव, अन्यमार्गः नास्ति. यत्किमपि कार्यं करोतु तदा अन्तरङ्गे द्वन्द्वम् आगच्छति. अद्य गीतावर्गं प्रति आगन्तव्यम् इति चिन्तनं कृतवन्तः. पूर्वमेव वयं चिन्तितवन्तः अद्य गीतावर्गं गच्छामि. गमनसमये मनसि गमनसमये इत्युक्ते तत्पूर्वं मनसि चिन्तनम् आगच्छति, ओ अद्य गन्तव्यं वा न वा, किम् अद्य शैत्यं भविष्यति इति अहं कुत्रापि पठितवान् किल? रात्रि शैत्यं भवेत्, किमपि कारणम्. अथवा ओ मम गृहे अहं गच्छामि चेत् मम पुत्राः न पठन्ति. पुत्रः भवन्तं दृष्ट्वा आगतवान् वा? इतः सर्वम् अस्माकं सङ्कल्पः एव. तस्य जन्म अभवत्, सः तस्य कार्यं करोति एव. किन्तु वयं चिन्तयामः अहमेव सर्वं करोमि इति एकः धृतराष्ट्रपदे उपविशति किल? धृतराष्ट्रः इत्युक्ते जानाति किल? धृति, तस्य आसन्दे महती इच्छा. धृतं राष्ट्रम् इत्युक्ते राष्ट्रे आलिङ्गनं कृत्वा तिष्ठति, न त्यजति. राष्ट्रम् इत्युक्ते किम्? एकैकस्य एकैकराष्ट्रमस्ति अस्माकं. तत्र तस्मिन् आसन्दे वयम् एवं ग्रहणं कृत्वा वयं तिष्ठामः, वयं न त्यजामः. मम साम्राज्यमेव मम गृहम् इदानीं. तस्मात् अहं चिन्तयामि मम पत्नी, मम पुत्रः, मम पुत्री अथवा गृहस्य कार्याणि एतत् सर्वम् अहमेव कुर्वन् अस्मि इति चिन्तयामि. भवान् 10 दिनानि गृहतः अन्यत्र कुत्रापि गत्वा पश्यतु, सर्वाणि कार्याणि सम्यक् एव चलन्ति. किमपि न भविष्यति. यदा वयं भारते आस्म तदानीमपि वयं चिन्तितवन्तः किल? यस्मिन् गृहे अहम् आसम्, अहं चिन्तितवान् आसम् अहम् अस्मि चेदेव एतत् चलति. कार्ये अपि, कार्यालयकार्ये अपि
अथवा गृहे अपि यस्मिन् कर्मणि वयं नियुक्ताः वयम् इदानीं चिन्तयामः वयं स्मः चेदेव एतत् कार्यं सर्वं चलति तत्र तदेव मम साम्राज्यं केवलं धृतराष्ट्र इति महाभारतस्य धृतराष्ट्रस्य दूषणं कर्तुं बहु सरलं किन्तु स्वयम् अहं धृतराष्ट्रपदे अस्मि इति एकवारं चिन्तयतु तदा वयम् अवगन्तुं शक्नुमः एवं तत्र एव उपविश्य तदेव कुरु इति वदति करोति यत्किमपि कार्यं करोति तस्मिन् समये अस्माकम् अन्तरङ्गे एकस्मिन् पार्श्वे के धर्मविचाराः एकस्मिन् पार्श्वे अधर्मविचाराः अधर्मविचाराः के कौरवाः धर्मविचाराः के पाण्डवाः तत्र पश्यतु मामकाः इति उक्तवान् मामकाः इत्युक्ते कः अर्थः मम जनाः कौरवाः पाण्डवाः इति वक्तुं शक्यते किल किमर्थं मामकाः इति उक्तवान् यः धृतराष्ट्रः इव अस्ति सः किम् इच्छति कौरवान् एव इच्छति कौरवाः इत्युक्ते दुर्योधनः दुःशासनः विकर्णः दुश्शला 100 नामानि सन्ति वयम् अग्रिमसप्ताहे एतत् विषये चिन्तयितुं शक्नुमः सर्वविधदुष्टस्वभावाः दुःशासनः शासनं नास्ति डिसिप्लिन् नास्ति अस्माकम् अन्तरङ्गे एव अस्ति किल दुःशासनः प्रातःकाले उत्थातव्यं किम् आवश्यकं डिसिप्लिन् आवश्यकं जीवने डिसिप्लिन् नास्ति चेत् 7 यत्र कुत्रापि गन्तव्यं 7 एव रेडि भवति बहुजनानां तादृशस्वभावः अस्ति 7 गन्तव्यं चेत् 7 पर्यन्तं किं करोति सः मृदो अलसः इव तत्र अटति समयस्य दुर्व्ययं करोति इत्युक्ते प्लानिङ्ग् नास्ति जीवने शासनं नास्ति स्वस्य उपरि निष्ठा नास्ति महती इच्छा अस्ति अन्ये सर्वे समयं पालयन्तु किल मम बहु अनुभवः अस्ति बस् स्टाप् गत्वा प्रतिष्ठां करोमि सर्वदा भवान् 7 आगच्छतु अहं 7 गत्वा तिष्ठामि चेत् सः न आगच्छति 5 जनैः आगन्तव्यमिति चिन्तयतु एकः सपाद 7 आगच्छति सपाद 7 आगच्छति सस्य त्वरा भवति गच्छामः अन्ये केपि न आगतवन्तः चेदपि जनानां स्वभावः एषः स्वयमेव निष्ठा पालनीया मया करणीयम् अन्ये कुर्वन्ति वा न चिन्तनीयम् अस्माभिः मया तत् करणीयं मम पत्नी करोति वा मम पुत्रः करोति वा मम गृहे अन्ये पालयन्ति वा इदानीमेव अस्माकं मनसि आगच्छति सत्यमेव मम पुत्रः कदापि ब्राह्ममुहूर्ते न उत्तिष्ठति इति वयं चिन्तयामः किन्तु वयं कदा उत्तिष्ठामः तादृशचिन्तनं वा आगच्छति एवं तदेव एककार्यं करोति तदा एतद् युद्धं चलति तदानीं यः अज्ञानी अस्ति इत्युक्ते धृतराष्ट्रः इत्युक्ते अज्ञानी धृतराष्ट्रस्य नेत्रं नास्ति इत्युक्ते कः अर्थः न पश्यति तस्य ज्ञानं नास्ति सः सः सर्वम् अन्धकारमेव तस्य ज्ञानं नास्ति तादृशः भवान् भवति चेत् भवतः अन्तरङ्गे विद्यमान दुष्टाः अथवा दुर्योधनादयः इत्युक्ते दुर्गुणाः एव भवतः मामकाः भवन्ति तत् परिवर्तनीयं गीतापठनेन इत्यर्थः भवतु अद्य वयम् एतावत् चिन्तनं कृतवन्तः सामान्यतया एतत् सर्वं वयं स्वयमपि चिन्तयितुं शक्नुमः इतोपि एकसप्ताहः अस्ति तस्मिन् विषये समग्रम् एकवारं चिन्तनं करोतु अहं चिन्तयामि श्लोकद्वयं वयम् अग्रे कुर्मः कारणम् अग्रिमश्लोकेषु बहु किमपि तादृशं नास्ति किञ्चित् यत्र अस्ति तस्मिन् विषये वयम् अधिकं चिन्तयामः अनन्तरम् अधिकं वक्तुं शक्नुमः अद्य तु अस्माकं प्रश्नोत्तरम् इति उक्तवन्तः किन्तु इदानीमेव 9:35 अभवत् तस्मात् प्रश्नाः सन्ति चेत् कृपया लिखित्वा प्रेषयन्तु सर्वे लिखित्वा प्रेषयन्तु अहम् एतस्य क्वश्चिन् अपि भवतां कृते प्रेषयामि वयम् इदानीं समापयामः समये आरम्भं कुर्मः समये समापयामः इति अस्माकं चिन्तनम् अग्रिमसप्ताहे वयं किञ्चित् समयं क्वश्चिन् आन्सर् निमित्तमपि वयं दद्मः अद्य वयं समापयामः इदानीम् एकवारं श्लोकम् उक्त्वा समापयामः धर्मक्षेत्रे कुरुक्षेत्रे
समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्ति